येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीम् अस्माकं प्राग्दिशीयप्रकरणम् आरब्धं। प्राग्दिशीयप्रकरणे प्रथमं सूत्रं तत्र अधिकारसूत्रमुक्तं, संज्ञासूत्रमुक्तं। तत्र प्राग्दिशो विभक्तिः इति। प्राग्दिशो विभक्तिः इति तत्र एतदपि अस्माभिः विभक्तिसंज्ञाविधायकं सूत्रमेतत्। विभक्तिसंज्ञाविधानेन तत्र न विभक्तौ तुस्माः इति लाभः अस्ति तत्र। तदनन्तरं पुनः त्यदादीनामः इति अकारविधानम्, अनन्तरम् उदात्तस्वरविधानं च, एतत् सर्वं तस्य विभक्तिसंज्ञाविधानस्य फलस्वरूपम् अस्ति। अर्थात् न विभक्तौ तुस्माः इति सकारमकारतवर्गादीनां संज्ञा न भवति। त्यदादीनामः इति आकारस्य विधानं भवति। तेन पुनः ऊडिदं पदाद्यपुम्नेभ्युः इति एकसूत्रमस्ति। तेन सूत्रेण उदात्तविचारः भवति। तत्र उदात्तस्वरविधानं भवति। तद् वैदिकविषयः। एवम् एतस्य प्रयोजनम् अस्ति। विभक्तिविधानस्य प्रयोजनानि किं? सर्वनामबहुभ्यो अद्व्यादिभ्यः इति सूत्रमपि वयं ह्यः दृष्टवन्तः। एतत् सर्वं सामान्यसूत्राणि, सामान्यनियमाः। यदा समयानुसारं तस्य तत्र विनियोगः करणीयः। तदनन्तरम् इतोपि एकं सामान्यनियमः, इदम इष् इति अग्रिमं सूत्रम्। इदम इष् इति सूत्रम्। इदम इष् इत्युक्ते इदमः इष् इति द्विपदं सूत्रम्। इदमः इष् इति द्विपदं सूत्रम्। तत्र इदं शब्दः, इदमः इत्युक्ते इदं शब्दस्य इत्यर्थः। इदमः इति इदं शब्दस्य किं भवति? इष् इति आदेशः भवति। कदा पर्यन्तं? प्राग्दिशः इति अनुवर्तते। प्राग्दिशः इति अनुवर्तते। तत्तावत् पर्यन्तं। यदा एते सर्वे नियमाः प्राग्दिशः इति पर्यन्तमेव भवति। तर्हि तत्र प्राग्दिशः इति तत्र अनुवृत्तिः। तदनन्तरं तत्र तद्धिताः ज्ञाप्रातिपदिकात् विधि इत्यादि तत्सर्वं भवति। विधिसूत्रमस्ति। विधिसूत्रमस्ति तत्र सूत्रस्य अर्थः प्राग्दिशीये परे, प्राग्दिशीये प्रत्यये परे, प्राग्दिशीये प्रत्यये परे इदं शब्दस्य स्थाने इष् इति आदेशः भवति। इष् अनेकाल्शित् सर्वस्य इति नियमः। अनेकाल्शित् सर्वस्य इति नियमानुसारम् इष् इति आदेशः षित् अस्ति। षित् अस्ति इति कृत्वा सर्वादेशः भवति। इदम् इत्यस्य स्थाने इ इति भवति। इदं शब्दस्य प्राग्दिशीये प्रत्यये परे इत्यर्थः। प्राग्दिशीये दिक्शब्देभ्यः इति सूत्रपर्यन्तं ये प्रत्ययाः कथयन्ति अग्रे, ते सर्वे विधास्यन्ति। तेभ्यः प्रत्ययेभ्यः परे इदं शब्दस्य स्थाने इष् आदेशः स्यात्। शकारग्रहणं सर्वादेशनिमित्तं, शकारग्रहणं सर्वादेशनिमित्तम् अस्ति इति एतस्य सूत्रस्य अर्थः। सन्दर्भानुसारम् अग्रे अग्रे उदाहरणानि भवन्ति। एतौ एतेतौ रथोः इति अग्रिमं सूत्रम्। एतेतौ रथोः इति रकारे परे थकारे परे, रकारादिप्रत्यये परे थकारादिप्रत्यये परे इत्यर्थः। रथोः इत्युक्ते रेफादौ धकारादौ च प्राग्दिशीये परे इत्यर्थः। अत्र पूर्वसूत्रस्य अपवादसूत्रमस्ति एतत्। इशः अपवादः, इशः अपवादः एषः। अत्र किं वदति? इदमः इति अनुवर्तते। अत्र पूर्वसूत्रात्
इदमः इति अनुवर्तते। इदं शब्दस्य एत इति आदेशः भवति, इत् इति आदेशः च भवति। तदेव इदं शब्दस्य एत इत् इति आदेशौ स्तः। कदा? यदा पूर्वोक्त प्रत्यये परे, कीदृश प्रत्यये परे? रेफादि प्राग्देशीय प्रत्यये परे, धकारादि प्राग्देशीय प्रत्यये परे। द्विविध प्रत्ययाः। किं किम्? एकं तु रेफादि, अपरं तु धकारादि। दिक्शब्देभ्यः पर्यन्तं ये प्रत्ययाः भवन्ति तेषु प्रत्ययेषु रेफादि प्रत्यये परे, धकारादि प्रत्यये परे च किं भवति? इदं शब्दस्य यथासंख्यम् अनुदेशः। यथासंख्यम् अनुदेशः इत्युक्ते रेफादि प्रत्यये परे इदं शब्दस्य स्थाने एत इति आदेशः भवति। धकारादि प्रत्यये परे इदं शब्दस्य स्थाने इत् इति आदेशः भवति। एत इति आदेशः, इत् इति आदेशः इति आदेशद्वयं तत्र भवति। इदं शब्दस्य स्थाने एत इत्। तत्र किं किम् अस्ति? तत्र स्पष्टमस्ति सूत्रार्थः। इदं शब्दस्य एत इत् इति आदेशौ स्तः रेफादौ थकारादौ च प्राग्दिशीये परे। इशः अपवादः इत्यपि उक्तम्। इशः अपवादः अर्थात् इदम इष् इति पूर्वसूत्रस्य अपवादसूत्रमस्ति एतत्। अर्थात् एत अनन्तरम् इत् त्यक्त्वा अन्ये प्रत्ययाः यदि प्राग्देशीय प्रत्ययाः परे भवन्ति चेत् इश आदेशः भवति। रेफादि प्रत्ययः परे भवति चेत् एत भवति। अपवादनियमः बलीयसी। अनन्तरं धकारादि प्रत्ययः परे अस्ति चेत् इत् अपि भवति। एतद् विहाय अन्यः कोऽपि प्रत्ययः परे भवति प्राग्दिशीय प्रत्ययः, तर्हि इदमः स्थाने इश आदेशः भवति इत्यर्थः। इतोपि एकः सामान्य नियमं प्रतिपादयति। एततो अन्, एततो अन्। एते सर्वे, एतेषां सर्वेषां प्रयोगः अग्रे दर्शयेत्। अग्रे तत्र उदाहरणानि भवन्ति। एतत् सर्वं सामान्य नियमः। एततो अन् द्विपदं सूत्रम्। एततः अन् इति द्विपदं सूत्रम्। एततः अन् इति द्विपदं सूत्रम्। तत्र एवमस्ति। प्राग्दिशः इति अनुवर्तते, तद्धिताः इति अनुवर्तते। प्राग्दिशीय प्रकरणमस्ति। प्राग्दिशीय प्रकरणमस्ति इति कृत्वा तत्र दिक्शब्देभ्यः इति सूत्रपर्यन्तं ये प्रत्ययाः विधीयन्ते ते परे भवन्ति चेत् एतद् इति शब्दस्य स्थाने अन् इति आदेशः भवति। अन् इति आदेशः भवति। तत्र एकः विषयः। एतत् शब्दस्य अन् आदेशः विधीयते। तर्हि एतत् शब्दस्य यदि एतत् शब्दस्य तत्र अन् आदेशे विधाने कृते तत्र एकः विषयः भवति। तर्हि एत इति आदेशद्वयं पूर्वं तत्र विहितमस्ति इदं शब्दस्य स्थाने। तर्हि तस्य विषये किं? तद् अत्र भवति वा न वा इति विषयः। तद् भवति, अत्रापि भवति। तदर्थं किं करणीयं भवति? योगविभागः कर्तव्यः इति आचार्यः कथयति। योगविभागः कर्तव्यः। तत्र प्रथमः योगः भवति एततः इति एकः योगः भवति। तत्र पूर्वसूत्रस्य प्रभावः भवति। एततः इति प्रथमसूत्रे एततः अर्थात् एतत् शब्दस्य एत
इत्त इत्यादेशौ स्तः रेफादौ थकारादौ च प्राग्दिशीये परे इति प्रथमयोगस्य अर्थः। योगद्वयम्। तत्र प्रथमयोगः एततः इति केवलम्। तर्हि एततः इति प्रथमयोगस्य अर्थः भवति, तत् तत्र दत्तमस्ति। एततः तत्र एततः एतेतौ एतैतौ स्तः रथोः इति। मनोरमां पश्यतु। प्राग्दिशीये प्रत्यये परे एतत् शब्दस्य अन् स्यात् इति अर्थः प्रतीयते। प्राग्दिशीये थोड़ा किञ्चित् मनोरमां पश्यामः। तत्र तत्र एवम् अस्ति। प्राग्दिशीये प्रत्यये परे एतत् शब्दस्य अन् स्यात् इति प्रतीतिः भवति। एवं सति एतत् शब्दस्य अनेव स्यात्, न तु एतेतौ इति। तत्र तादृशरूपाणि तु दृश्यन्ते, तर्हि कथम् इति प्रश्नः। न तस्य उत्तरमस्ति योगविभागः इति। तस्य उत्तरमस्ति योगविभागः इति। तर्हि एतत् इति एतदः इति प्रथमसूत्रम्। तस्य शेषपूरणम् एतेतौ रथोः इति। एतत् शब्दस्य एतेतौ स्तः। एतत् शब्दस्य स्थाने एत इत्यादेशः भवति अथवा इतौ इत्यादेशः भवति। इत इत इति आदेशः भवति। इत् इति आदेशः भवति। कत्र कुत्र रेफ थकारादौ प्रत्यये परे इति। तत्र एतर्हि इत्थम् इत्यादि उदाहरणानि भवन्ति। तदग्रे भवति। एतर्हि इत्थम् इत्यादि उदाहरणानि भवन्ति एतत् शब्दस्य स्थाने। द्वितीयं सूत्रम् अन् इति सूत्रं द्वितीयम्। तत्र एतद् इति अनुवर्तते, रथोः इति नानुवर्तते। तथा च एतत् एतत् इत्यस्य अन् स्यात् प्राग्दिशीये प्रत्यये परे इति भवति। एतद्वाक्यम् एतद्वाक्यम् इति द्वितीयं वाक्यम्। अर्थात् एवं सूत्रस्य अर्थद्वयम्। प्रथमार्थः किमस्ति? एतत् प्रथमार्थः एषः। प्रथमयोगस्य अर्थः एषः। एतत् द्वितीयस्य एतत् अर्थात् द्वितीयस्य प्रथमयोगस्य अर्थः एतत् शब्दस्य एतैतौ स्तः रेफतकारादौ प्रत्यये परे इति प्रथमयोगस्य अर्थः। तस्य उदाहरणमस्ति एतर्हि इत्थम् इत्यादि उदाहरणानि। द्वितीयं पदम् अन् इति। अन् इत्यत्र एततः इति अनुवर्तते। तर्हि एतत् शब्दस्य अन् स्यात्, अन् इति आदेशः स्यात् प्राग्दिशीये परे इति भवति। तस्य उदाहरणमस्ति अतः, अत्र इति उदाहरणम्। अतः अत्र इति उदाहरणम्। तत्र अनादेशे नकारस्य इत्संज्ञायाम् अकारः अन्तादेशः स्यात् इति एकः विषयः। तत्र आचार्यः वदति तत्र एवं नास्ति। तत्र एततः इति अनेकाल्त्वात् सर्वादेशः अनन्तरं नलोपप्रातिपदिकान्तस्य इति तत्र नकारस्य लोपः भवति इति अग्रे। तत् प्रक्रियादशायां वयं पश्यामः। यदा प्रक्रियाः भवन्ति तदा वयं तत्र पश्यामः। इदानीं वयम् अग्रे गच्छामः। यदा एतस्य प्रक्रिया भवति तर्हि तत् स्पष्टं भवेत् अग्रे। अग्रिमनियमः सर्वस्य सो अन्यतरस्यां दि। सर्वस्य सो अन्यतरस्यां दि। सर्वस्य सः अन्यतरस्यां दि इति पदच्छेदः। सर्वस्य सः अन्यतरस्यां दि इति पदच्छेदः।
तत्र सर्वस्य सह अन्यतरस्यां दि सर्वस्य प्राग्दिशीये इति अनुवृत्तिः अस्ति। तत्र प्राग्दिशः तद्धिताः ज्ञाप्रातिपदिकात् इति सर्वं तत्र यथापूर्वं भवति। तत्र किमस्ति दि दि इत्युक्ते दगारादौ प्रत्यये परे। कीदृश दगारादौ प्रत्यये परे? तस्य विशेषणमस्ति प्राग्दिशीये दगारादौ प्रत्यये परे। प्राग्दिशीय प्रकरणान्तर्गत दिक्शब्देभ्यः पर्यन्तं प्राग्दिशीय प्रकरणान्तर्गत दगारादौ प्रत्यये परे इत्यर्थः। प्राग्दिशीय प्रकरणान्तर्गत दकारादि प्रत्ययः यदि परे भवति चेत् किं भवति? सर्वशब्दस्य स्थाने सः इति विकल्पेन आदेशः भवति। अन्यतरस्याम् इति अस्ति। अन्यतरस्याम् इत्यनेन किं ज्ञातव्यं? तत्र वैकल्पिक नियमः विकल्पेन स्यात् इत्यर्थः। सूत्रार्थः स्पष्टः। अर्थात् दि इति सप्तमी एकवचनं प्राग्दिशीय विशेषणम् अर्थात् दकारादौ प्राग्दिशीये दकारादि प्राग्दिशीये प्रत्यये परे सर्वशब्दस्य स्थाने किं भवति? स इति आदेशः स्यात् विकल्पेन पक्षे। पाक्षिकं रूपम् एतत् पाक्षिकनियमः। प्राग्दिशीये दकारादौ प्रत्यये परे सर्वस्य सः वा स्यात्। स्पष्टः अस्ति इति कृत्वा अहम् अग्रे गच्छामि। सूत्रार्थः सरलः स्पष्टः च। पञ्चम्यास्तसिल् इति अग्रिमं सूत्रं, प्रसिद्धं सूत्रमेतत् पञ्चम्यास्तसिल् इति। पञ्चम्यन्तेभ्यः किमादिभ्यः तसिल् वा स्यात् इति सूत्रार्थः। किं सर्वनाम बहुभ्यो अद्वादिभ्यः इति सूत्रम् अत्र अनुवर्तते। किं सर्वनाम बहुभ्यः अद्वादिभ्यः इति सूत्रम् अनुवर्तते। विभक्तिः इति अनुवर्तते। समर्थानां प्रथमात् वा इति सूत्रात् वा इति अनुवर्तते। सूत्रार्थः पञ्चम्यन्तेभ्यः किमादिभ्यः, किं सर्वनाम बहु इति भवन्तः स्मरन्ति, अद्वादिभ्यः इति विभक्तिसंज्ञकाः भवन्ति। किम् आदिभ्यः तसिल् इति प्रत्ययः वा स्यात्। स्वार्थिक प्रत्ययः एते। यदा पञ्चमी अर्थः अस्ति चेत् एतस्य तसिल् इत्यस्यापि पञ्चमी एव अर्थः भवति, पञ्चमी विभक्ति अर्थः एव भवति, विशेषार्थः न भवति। तद् वयम् आदौ एव उक्तवन्तः। एतेषां प्रत्ययानां विशेषार्थनिर्देशः पाणिनिना न कृतः। तेन कारणेन एते सर्वे प्रत्ययाः स्वार्थिकाः प्रत्ययाः इति। तर्हि तत्र पञ्चम्यास्तसिल्, पञ्चम्यन्तेभ्यः किमादिभ्यः तसिल् इति प्रत्ययः वा स्यात् विकल्पेन भवति इति अयं नियमः। एतद् पञ्चम्यन्तशब्देभ्यः कीदृशशब्देभ्यः, केभ्यः शब्देभ्यः? किं पुनः सर्वनाम, तदनन्तरं बहु, तद्विद्वा इत्यादिकं त्यक्त्वा तेभ्यः शब्देभ्यः तसिल् प्रत्ययः विकल्पेन स्यात् इति सूत्रार्थः। वा इति सर्वत्र भवति, कारणं तत् समर्थानां प्रथमाद् वा इति अत्र वयं सर्वत्र तस् भवति एव। तेन इतोपि एकं सूत्रं, तदनन्तरम् उदाहरणानाम् आरम्भः भवति। कुतिहोः इति अग्रिमं सूत्रम्। कुतिहोः किमः इति अनुवर्तते। पूर्वसूत्रात्
किमः इति अनुवर्तते। किमः इति अनुवर्तते। किमः किमः कुः इति सूत्रमस्ति। तत्र किमः इति किमः कः इति सूत्रमस्ति। तस्मात् सूत्रात् किमः इति अनुवर्तते। अष्टन आविभक्तौ इति सूत्रमस्ति। तस्मात् सूत्रात् विभक्तौ इति अनुवर्तते। वस्तुतः प्रसंगवशात् आगतं सूत्रमेतत्, प्रकरणवशात् नास्ति। प्रसंगवशात् तत्र अस्मिन् प्रकरणे नास्ति एतत्। एतत् सप्तमाध्यायस्य द्वितीयपादस्य सूत्रमस्ति। कूतिहोः इति सप्तमाध्यायस्य द्वितीयपादस्य 100+4 तत्र। तेन कारणेन तत्र अनुवृत्ति मध्ये भेदः स्यात्। तत्र अनुवृत्ति किमः कः इति सूत्रात् किमः इति अनुवर्तते। तदनन्तरं पुनः अष्टन आविभक्तौ इति सूत्रात् विभक्तौ इति अनुवर्तते। तत्र सूत्रार्थः एवं भवति। किमः किमः स्थाने किम् इत्यस्य स्थाने कु इति आदेशः भवति। किं तादौ हादौ च विभक्तौ परतः। तादौ हादौ च विभक्तौ परतः। तादौ हादौ इत्युक्ते तकारादि हकारादि विभक्ति प्रत्यये परे किं भवति, किम् इत्यस्य स्थाने कु इति आदेशः भवति इत्यर्थः। तकारादौ हकारादौ च विभक्ति प्रत्यये परे। यदा पंचम्यास् तसिल्, तसिल् इति इदानीं विभक्ति प्रत्ययः, कारणं तस्य विभक्ति संज्ञा अस्ति। तर्हि तस् तादि अस्ति। तादि अस्ति चेत् किम् इति शब्दात् तसिल् भवति चेत् कुतः इति रूपं भवति। ज्ञातं खलु कुतः इति कथं रूपं भवति। कुतः इति, कुतः इत्यस्य किं शब्दात् तसिल् प्रत्ययः। पंचम्यन्त किं शब्दः, पंचम्यन्त किं शब्दात् तसिल् प्रत्ययः। सुबो धातु प्रातिपदिकयोः इति नियमं वयं जानीमः। सुबो धातु प्रातिपदिकयोः इति नियमेन तत्र पंचमी प्रत्ययः सुप्पु प्रत्ययस्य लोपः भवति। सुप्पु प्रत्यय अन्यथा किं भवति, कि किं ङसि तसिल्। प्रक्रिया कथं भवति, किम् एकवारं किञ्चित् डिटेल् वदामि। सूत्रार्थः स्पष्टः जातः खलु। इदानीं किमः कुः स्यात् तादौ हादौ च विभक्तौ परतः। सूत्रार्थः स्पष्टः। किम् इत्यस्य स्थाने कु इति आदेशः भवति। तकारादि प्रत्यये हकारादि प्रत्यये परे। कीदृश प्रत्यये परे, विभक्ति प्रत्यये परे। विभक्ति संज्ञा तत्र आवश्यकी अस्ति। राइट। तर्हि कुतः इति रूपं भवति। कुतः कस्मात् इत्यर्थे कुतः कहाँ से, कस्मात् इत्यर्थे कुतः इति रूपम्। तर्हि किम् इति शब्दः पंचम्यन्त किम्। तर्हि किं ङसि, ङसि इति प्रत्ययः तत्र भवत्येव। पूर्व उदाहरणेषु अपि भवति, केवलम् अहम् अत्र विभक्ति प्रत्ययः अस्ति इति दर्शयितुं तदुक्तवान्। किं ङसि पंचम्यास् तसिल् इति सूत्रेण तसिल् प्रत्ययः। तर्हि किं ङसि तसिल्। सुपः लुक् भवति, सुपः लुक् लोपः भवति सुपो धातु प्रातिपदिकयोः। तर्हि किम् अवशिष्यते, किं तसिल्। तकारादि प्रत्ययः अस्ति। तकारादि तसिल् मध्ये लकारः इत् भवति, अकारः इत् भवति। अवशिष्यते तस्। लकारः इत् भवति। तत्र लकारस्य इत् ग्रहणेन स्वरविधानार्थमस्ति। तत् लिति, लिति इति सूत्रमस्ति, स्वरविधायकसूत्रमस्ति। तेन तत्र स्वरविधानं भवति तसिल् मध्ये। तर्हि तत्र किं तस्, किं तस्। इदानीं तकारादि विभक्ति प्रत्ययः परे अस्ति। तकारादि विभक्ति प्रत्ययः परे अस्ति इति कृत्वा कूतिहोः इति सूत्रेण किम् इत्यस्य स्थाने कु इति आदेशः। कु इति आदेशः। तर्हि किं भवति, कुतस् इति भवति। कुतस् इति प्रातिपदिकम्।
कुतस् इति प्रातिपदिकात् सुप्रत्ययः भवति। अव्ययसंज्ञा अस्ति एतस्य। तद्धितश्च असार्व विभक्तिः इति सूत्रेण तत्र अव्ययसंज्ञा अस्ति। तद्धितश्च असार्व विभक्तिः इति सूत्रेण तत्र अव्ययसंज्ञा अस्ति। अव्ययसंज्ञा भवति चेत् अव्ययाद् आप्सुपः इति सूत्रेण सुपः लोपः भवति। अव्ययाद् आप्सुपः इति तद्धितं तत्र अव्ययप्रकरणं पश्यतु। तत्र एतत् सूत्रमस्ति। अव्ययाद् आप्सुपः इति सूत्रं भवति तत्र। तर्हि तत्र सुप् प्रत्ययस्य लोपः भवति। तर्हि कुतस् इत्येव अवशिष्यते। सु इत्यस्य लोपः जातः। कुतस् इति भवति चेत् पुनः सकारस्य रुत्वे विसर्गे कुतः इति रूपं भवति। कुतः इति रूपं भवति। स्पष्टं? पुनरेकवारं पश्यामः। किं ङसि तसिल्। ङसि इत्यस्य लोपः भवति सुबोधातु प्रातिपदिकयोः सुप्लुक्। किं तसिल् अनुबन्धलोपे किं तस् कु तिहोः इति सूत्रेण कु आदेशः कु तस् सुप्रत्ययः। सुप्रत्ययस्य पुनः तस्य अव्ययसंज्ञा तद्धितश्च असार्व विभक्तिः। अव्ययाद् आप्सुपः इति सूत्रेण सुप्रत्ययस्य लुक् लोपः अवशिष्यते। कुतस् सकारस्य ऋत्वे विसर्गे कुतः इति रूपं प्राप्नोति। वैकल्पिकमस्ति नियमः। वैकल्पिकनियमः अस्ति इति कृत्वा कस्मात् इत्यपि रूपमस्ति। कुतः इत्यपि कस्मात् इत्यपि रूपद्वयं तदेव तत्र दत्तमस्ति भवतां पुस्तके। कुतः कस्मात् इति। कुतः कस्मात् इति अस्ति। तदनन्तरं यतः इति रूपं। यतः यतः इति किं भवति? यत् शब्दः यस्मात्। यस्मात् इत्यर्थे यतः शब्दः अस्ति। यत् शब्दः एवमेव पूर्वोक्तप्रकारेण सर्वप्रक्रियाः भवन्ति। यत् यस्मात् इत्यर्थे यस्मात् यत् ङसि तसि प्रातिपदिकं भवति यतस्। अन्य सर्वम् इदानीं पूर्वविवृतं मया वक्तव्यं नास्ति। तस्सिल् मध्ये अनुबन्धलोपः ङसि प्रत्ययस्य लोपः। तर्हि यत् तस्। तत्र किं भवति? विभक्ति प्रत्यये परे त्यदादीनामः इति अत्वं भवति यत् इत्यस्य। भवन्तः स्मरन्ति? त्यदादीनामः अहं पूर्वम् उक्तवान्। एतस्य विभक्तिसंज्ञायाः लाभः तत्र त्यदादीनामः इति सूत्रेण किं भवति? यच्छब्दः यच्छब्दस्य पञ्चम्यन्तं सुप्पुलुक तसिल् विभक्ति तस्मिन् परे त्यदाद्यत्वं। तर्हि तकारस्य स्थाने अकारः भवति। य अभवति। य अभवति चेत् पररूप एकादेशः भवति। पररूप एकादेशः भवति। पररूपे एकादेशे किं भवति? त्यदाद्यत्वं भवति पररूपं च भवति। पररूपं भवति चेत् य इति अवशिष्यते। य यतस् इति प्रातिपदिकं। यतस् इति प्रातिपदिकं। यत् तस् तकारस्य स्थाने अकारः भवति त्यदादीनामः। पूर्वरूप पररूप एकादेशः भवति। पररूप एकादेशः भवति। तत्र पररूप एकादेशे सति तत्र किं भवति? य य तस्। य तस् इति स्थिते किं भवति? पुनः य तस् इति स्थिते यतस्। यतस् इति स्थिते पुनः सुप्रत्ययः। सुप्रत्यये
पुनः एवं सर्वं यथा पूर्वं तत्र किमपि नवीनं नास्ति। नवीनता नास्ति, अर्थात् सर्व अव्ययसंज्ञा भवति, अव्ययसंज्ञा भवति चेत् सुप्रत्ययस्य लोपः भवति, लोपः भवति चेत् तत्र पुनः किमपि तत्र तावदेव। यतः इति रूपं भवति, यतः। एवमेवं ततः इति रूपमस्ति, ततः, ततः इति रूपमस्ति, ततः इति तस्मादित्यर्थः। एकनिमेषः। ततः इति रूपम् भवति, ततः तच्छब्दः, तच्छब्दः, तच्छब्दात् किं भवति, तच्छब्दात् तस्मात् इत्यर्थे ततः इति, तस्मात्, तस्मात् इत्यर्थे, तस्मात् इत्यर्थे ततः इति रूपं भवति। तत्र कथं भवति, तत् ङसि, तत् ङसि, तच्छब्दः, तच्छब्दात् ङसि प्लस तसिल्, तसिल्। तर्हि कथम एवं पूर्वोक्त प्रकारेण सर्वं यथा पूर्वं सर्वं भवति, अर्थात् तत् भवति, तद् अनन्तरं पुनः तसिल् भवति, तद् इति त्यदादीनामः इति आप्तं भवति, पररूप एकादेशः भवति। तर्हि तकारः, तकारस्य तत् तस् सुप्रत्ययः, तस् सुप्रत्ययः, तत् सुप्रत्ययः भवति चेत् अन्य सर्वं यथा पूर्वं भवति, ततः। तत्र तस्मात् इत्यर्थे ततः इति रूपं भवति। अग्रिमं रूपमस्ति अतः। एतत् शब्दः, एतत् शब्दात् अतः इति रूपं भवति, एतस्मात्, एतस्मात् इत्यर्थे अतः। यदा वयं वदामः किल एतस्मात् कारणात् इत्यर्थे अतः इति शब्दः भवति, अतः भवति। अतः इति भवति, एतस्मात् इति भवति, एतस्मात्। एतत् शब्दः, एतत् शब्दात् तसिल् प्रत्ययः, एतत् तस्, एतत् तस्। तसिल् सुब्लुक्, एतत्, एततो अन् इति सूत्रं स्मरतु, एततो अन्। तकारादि प्रत्ययः अस्ति खलु, तादौ हादौ परे इति उक्तं खलु, तकारादि प्रत्ययः, तकारादि प्रत्ययः भवति चेत् एततो अन् इति सूत्रेण तत्र किं भवति, अन् इति सर्वादेशः भवति, नकारस्य लोपः भवति, अन् इति सर्वादेशः, एतत् इति शब्दस्य स्थाने अन् इति भवति, सर्वादेशः भवति। तर्हि अन् इति भवति, अन् इति भवति चेत् अन् इत्यस्य लोपः न भवति, अन् इति नकारस्य लोपः न भवति, तदपि स्मरतु भवन्तः। अन्यथा न विभक्तौ तुस्माः अस्ति खलु, अन् इत्यस्य लोपः तत्र न भवति, अन् इत्यस्य न लोपप्रातिपदिकान्तस्य इति लोपः भवति, रैट् रैट्, क्षम्यतां, तत् प्रत्ययस्य स्थाने नास्ति, प्रकृतिस्थाने अस्ति खलु अन्, रैट् रैट्। तर्हि तत्र किं भवति, अन् इति भवति, अन् तस् भवति, न लोपप्रातिपदिकान्तस्य इति सूत्रेण तत्र नकारस्य लोपः भवति। तर्हि अ तस्, अतस्, अतस्, अतस् इति रूपं भवति, अतः इति। अन्य सर्वं समानं, तद्धितश्च सार्वविभक्तिः इति, तदनन्तरं पुनः अव्ययादाप्सुपः इति, तत्सर्वं वस्तुतः समानं, तत्र किमपि विशेषः न, कोऽपि विशेषः नास्ति।
अग्रिमं रूपं तत्र किमस्ति इतः इतः इति इतः इति शब्दः इतः इति शब्दस्य कथं भवति इदं शब्दात् पञ्चम्यन्तात् तस्य अस्मात् इति शब्दः भवति खलु अस्मात् इदं शब्दस्य पञ्चम्यन्त शब्दः नाम अस्मात् इति शब्दः अस्मात् इत्यर्थे इतः इति प्रयोगः इतः अस्मात् प्रदेशात् गच्छति अर्थे इतः गच्छति इति अत्रतः इत्यादि प्रयोगः नास्ति इतः इति वक्तव्यम् जनाः अत्रतः तत्रतः इत्यादि प्रयोगं कुर्वन्ति अत्रतः इति प्रयोगः न भवति तस्सिल् इति वस्तुतः मूलप्रातिपदिकात् भवति अत्र इति एक अव्ययशब्दात् पुनः तस्सिल् प्रत्ययः न भवति त्र इति ऑलरेडी एक प्रत्ययः अस्ति सप्तम्यर्थकः त्र इति सप्तम्यास्त्रल् इति अग्रे वयं पठामः तर्हि पुनः एकत्र त्रल् प्रत्ययः विभक्ति प्रत्ययः भवति तत् उपरि पुनः तस्सिल् इति पुनः प्रत्ययः न भवति तेन कारणेन तद् स्पष्टं तत्र तेन तथा प्रयोगः न करणीयः जनाः वदन्ति सामान्यतः बहूनां ज्येष्ठानां मुखतः अपि अहं श्रुतवान् अत्रतः तत्रतः इत्यादि प्रयोगः तथा प्रयोगः न भवति इतः ततः इति वक्तव्यमस्ति तत्र कुत्रतः इत्यादि प्रयोगः न भवति कुत्र इति कुत्र कुतः इति कुतः एतद्वयं भिन्नं भिन्नमस्ति तर्हि इतः इति शब्दः इतः एते सर्वे नित्य व्यावहारिकाः शब्दाः वस्तुतः एतस्य प्रक्रियां वयं न पठितवन्तः पूर्वं तावदेव अन्यत् किमपि नास्ति एते सर्वे शब्दाः परिचिताः शब्दाः एते तद्धितरूपाणि सन्ति इत्यपि जनाः न जानन्ति केवलं वदन्ति सर्वे अस्तु नाम आवश्यकता अपि नास्ति सर्वैः एतत् सर्वं ज्ञातव्यम् इत्यपि नास्ति प्रयोगः करणीयः व्याकरणं केचन पठन्ति व्याकरणं तु सर्वे न पठन्ति केचन पठन्ति अन्यैः प्रयोगः करणीयः इतः अस्मात् इदं शब्दः इदं शब्दात् तस् प्रत्ययः सर्वत्र ङसि प्रत्ययः योजनीयः तस्सिल् यत्र यत्र भवति तद् इदानीं विशेषतया वक्तव्यं न इदं शब्दः इदं शब्दात् पञ्चम्यन्तात् तस्सिल् सुप्लुक् इदम् इष् इदम इष् इति भवति इदम इष् इदं शब्दस्य स्थाने इष् आदेशः शकारस्य संज्ञालोपः इतस् इतस् एतत् सर्वं पूर्व उक्तसूत्राणि इदानीं सर्वत्र आगतानि भवन्तः यदा वयं पूर्वं पठितवन्तः तत्सर्वं तानि सर्वाणि सूत्राणि इदानीम् अत्र आगतानि एतैतो रतोः एततो अन् इदानीम् आगतम् इदानीम् इदम इष् आगतम् एवं एकं सर्वसूत्राणि आगच्छन्ति अत्र तत् पूर्वनियमाः तर्हि तत्र किम् अभवत् इतः इति अभवत् इतः इतः इति राइट अमुतः इति अग्रिमम् अमुतः अमुष्मात् इति इतः इत्येव अर्थः अधः शब्दः सर्वनाम शब्दः कारण सर्वेषां सर्वनाम शब्दानाम् एवं भवति खलु तर्हि एकम् अपरम् उदाहरणं दर्शितम् अमुष्माद् इत्यर्थे अधस् इति प्रातिपदिकम् अधस् अधस् इत्यस्य पञ्चमी एकवचनमस्ति अमुष्मात् तर्हि अधस्तस् अधः शब्दः पञ्चम्यन्तात् तस्सिल् प्रत्ययः तत्र उत्वम् अत्वं च भवति तद् भवन्तः जानन्तु तत्र किं भवति किं सूत्रमस्ति उत्वम् अत्व विधायकसूत्रमस्ति खलु इदानीं सूत्रं न स्मरामि अधसोसेर् धातुदोमः इति अग्रिमं सूत्रं तत्र सूत्रमस्ति अधसोसेर् धातुदोमः इति सूत्रमस्ति भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति
अधसोऽस्यर्धानं तत्र उत्वं भवति मत्वं भवति तेन अमु इति रूपं भवति अमु तत्र अधशब्दस्य दकारस्य स्थाने मकारादेशः भवति अनन्तरम् उकारादेशः भवति तर्हि अमु इति भवति तत्र अमु अमु प्लस तत्र तस् अमुतस् सुप्रत्ययः सुप्रत्ययस्य लोपः भवति सकारस्य ऋत्वे विसर्गे अमुतः इति रूपं भवति अग्रिमं बहुतः बहु इति शब्दः बहुशब्दादपि एवमेवं भवति बहु इति शब्दः बहुभ्यः बहुभ्यः इत्यर्थे बहुतः इति प्रयोगः बहुभ्यः इत्यर्थे बहुशब्दः बहुशब्दात् तस् प्रत्ययः बहुशब्दात् तस् प्रत्ययः तस् प्रत्यये बहुतस् सकारस्य ऋत्वे विसर्गे बहुतः इति पूर्वोक्तं यत् सर्वम् द्व्यादेस्तु द्वाभ्याम् इति भवति किमर्थं तत्र द्व्य आदीनां तत्र वयम् उक्तवन्तः तेषां कृते एतत् अप्लिकेबल् नास्ति तत्र वयम् अस्माकं पूर्वसूत्रे तथा वयं किं नाम किं सर्वनाम बहुभ्यो अद्व्यादिभ्याम् इति तत्र तस्य तत्र योगः नास्ति तेन कारणेन तत्र द्वि इति शब्दः अस्ति चेत् द्विशब्दात् भ्यां प्रत्यये द्वाभ्याम् इति रूपं भवति तत्र द्वितः इति रूपं न भवति द्वितः इति रूपं न भवति इति तद् दर्शयितुम् आचार्यः तत्र द्वाभ्याम् इति तत्र उक्तवान् द्वाभ्याम् अग्रिमं तत्र उदाहरणम् सूत्रमस्ति तर्हि एतत् पूर्णम् अभवत् इदानीं सर्व उदाहरणानि जातानि अग्रिमं सूत्रमस्ति तसेश्च तसेः च किं सर्वनाम बहुभ्यः परस्य तसेः तसेः च इति तसिल् इति अनुवर्तते किं सर्वनाम बहुभ्यो अद्व्यादिभ्यः इति सूत्रमपि अनुवर्तते किं सर्वनाम बहुशब्देभ्यः परे तसि इति भवति तसि प्रत्ययः भवति चेत् तस्य स्थाने तसिल् आदेशः भवति तसि इति अग्रे भवति तत्सर्वम् अग्रे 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 वयं पश्यामः अर्थात् अत्र एतेन तसि इति विधानेन तसि इत्यस्य स्थाने तत्र तसिल् विधानेन कः लाभः स्वरार्थं विभक्त्यर्थं च वचनम् अर्थात् तसि इत्यस्य स्थाने तसिल् इति आदेशः भवति चेत् लकारः इत् भवति लकारः इत् भवति चेत् लिति इति सूत्रेण उदात्त विधानं भवति तत्र कुतः यतः ततः इत्यादि उदाहरणानि अत्रापि भवति किं सर्वनाम बहुभ्यः तत्र तसि प्रत्यय विधायकं सूत्रमस्ति प्रतियोगे पंचम्यास्तसिः इति सूत्रमस्ति प्रतियोगे पंचम्यास्तसिः इति एकं सूत्रम् अपादाने च अहीयत रुहोः इति द्वितीयं सूत्रम् एताभ्यां सूत्राभ्यां तसि प्रत्ययः विधीयते पंचम्यर्थे
सूत्रद्वयं प्रतियोगे पञ्चम्यास्तसिः इति मनोरमायाम् अस्ति सर्वं मनोरमां पश्यन्तु अत्र अस्ति प्रतियोगे पञ्चम्यास्तसिः अपादाने च अहीयरुहोः इति वक्ष्यमाणस्य तसेरित्यर्थः एतस्मिन् प्रकरणे अग्रे आगच्छति तेन कारणेन अहम् इदानीम् अस्य विवरणं न करिष्यामि अधिकं कारणम् एतद् अग्रे अस्माभिः पठनीयमस्ति अस्मिन्नेव प्रकरणे एतद् वक्ष्यमाणमस्ति तर्हि तसि इत्यस्य स्थाने तसिल् इति करणेन कः लाभः समानमेव भवति खलु तसि इति भवति चेदपि तस् भवति तसिल् इति करोति चेदपि तस् भवति तर्हि एतेन प्रयत्नेन वृथा प्रयत्नः वा एषः एतेन कः लाभः इति चेत् तत्र कारणद्वयं तसि इत्यस्य विभक्तिसंज्ञा नास्ति तसिल् इत्यस्य विभक्तिसंज्ञा अस्ति तर्हि एतद् विभक्तिसंज्ञकत्वं प्राप्नोति एकं तेन अन्यकार्याणि भवन्ति तत्सम्बन्धी विभक्तिकार्याणि भवन्ति द्वितीयः स्वरार्थं स्वरार्थं नाम किमस्ति लकारः इत् भवति चेत् लिति इति सूत्रमस्ति स्वरसूत्रमस्ति स्वरविधायकं सूत्रमस्ति लिति लिति इति सूत्रेण तस्य किं भवति प्रत्ययात् पूर्वस्य अचः उदात्तसंज्ञा भवति इत्युक्ते तत्र कुतः कुतः इति तस् प्रत्ययात् पूर्वं यः कु इत्यस्य उकारः भवति तस्य उदात्तः भवति कुतः यतः ततः इत्यादि इत्यादि सर्वत्र उदात्त स्वर निमित्तम् एतस्य विधानं प्रयोजनं तर्हि एवं प्रयोजनद्वयम् अस्ति तसि इत्यस्य स्थाने तसिल आदेशकरणेन प्रयोजनद्वयम् एकं तु स्वरं स्वरविधानम् अपरं तु विभक्ति संज्ञा प्राप्ति इति द्वयमस्ति इतोपि एकं सूत्रं पर्यभिभ्यां च तत्र विभक्ति संज्ञा पूर्वसूत्रे विभक्ति संज्ञा करणेन लाभः नाम त्यदादीनामः इति अत्वादिकं भवति विभक्ति प्रत्ययः परत्वेन अन्यथा तसि इति विभक्ति प्रत्ययः न भवति तेन अन्यत् किमपि न पर्यभिभ्यां च इति अग्रिमं तसिल् इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययाः परश्च इति अधिकारः परि अभि इति आभ्यां तसिल् स्यात् परिशब्दात् अभिशब्दात् तसिल् स्यात् इत्यर्थः तत्र तसिल् भवति सर्वशब्दः तसिल् शब्द कस्मात् कस्मात् भवति परि इत्यस्मात् भवति अनन्तरम् अभि इत्यस्मात् भवति भवन्तः जानन्ति परितः परितः अभितः अभितः परितः समयाः निकषाः प्रतियोगेऽपि इति सूत्र स्मरतु वार्तिकं स्मरतु कारकप्रकरणे अभितः परितः समया निकषाः प्रतियोगेऽपि इति तत्र द्वितीया विभक्ति विधायकं तत्र अस्ति सर्व उभयार्थाभ्यामेव तत्रापि नियमः अस्ति तत्र वार्तिककारः वदति सर्व इत्यर्थे अनन्तरम् उभय इत्यर्थे केवलम् एतस्मिन् अर्थे तत्र तसिल् प्रत्ययः भवति इति नियमः कृतः तत्र वार्तिककारः वदति तत्र कस्मिन् कस्मिन् अर्थे भवति सर्व इत्यर्थे भवति यदा अन्यथा उभय पार्श्वे इति यदा वयं वदामः न परितः इति यदा वयं वदामः न यदा परितः इति तत्र सर्व इत्यर्थे अभितः परितः इति तर्हि अत्र नियमः अस्ति तसिल् प्रत्ययः तत्र सीमितः भवति तस्य अर्थः द्वयोः शब्दयोः अर्थे सीमा मर्यादा भवति कारण परि इत्यस्य चतुर्षु भागेषु इत्यर्थः केवलं भवति सर्व
चारों ओर। अभि इत्यस्य द्वाभ्याम् इति पार्श्वद्वये इति। चोरम् अभितः आरक्षकाः भवन्ति इत्युक्ते चोरस्य पार्श्वद्वये आरक्षकौ स्तः। अभितः इत्यस्य अर्थः सीमितः मर्यादितः पार्श्वद्वये इति। परि इत्यस्य अर्थः अस्ति सर्व। परि इत्यस्य सर्व, अभि इत्यस्य पार्श्वद्वये इति अर्थमर्यादा कृता। परि इत्यस्य सर्व, अभि इत्यस्य उभय इति अर्थाभ्यामेव तसिल् प्रत्ययः भवति इति तत्र मर्यादितः। उदाहरणं पश्यामः। परितः इति उदाहरणं। परितः इति तत्र परि इति अस्ति। सर्व परि शब्दात् अव्ययं, परिशब्दात् तस्, परितस्। तत्र सर्व नियमाः, पूर्वोक्त नियमाः, तस्य अव्ययसंज्ञा इत्यादिकं, सुप्रत्ययः अव्ययसंज्ञा इत्यादिकं भवति। तद्भूत्वा परितस् परितः इति रूपं भवति। परितः। अभितः इति अग्रिमं रूपम्। अभितस्। तर्हि यत्र उभयत्रापि भिन्न अर्थेषु तसिल् प्रत्ययः न भवति। यदा अन्यत्र तु भिन्नार्थे अन्यप्रयोगः भवति चेत् भिन्नार्थः भवति। अन्यत्र केवलं एतत् केवलम् अत्र न भवति। अन्यत्र तु केवलं तसिल् प्रत्यये अर्थद्वयमेव भवति, अन्यथा तु भिन्नार्थः भवति। परिषिञ्चति, अभिषिञ्चति इत्यादि उदाहरणानि भवन्ति। तत्र तसिल् प्रत्ययः न भवति, कारणं तत्र उपरि, आभिमुखे इत्यादि अर्थाः भवन्ति। तेन कारणेन तत्र तु परिषिञ्चति इत्यत्र परितः सिञ्चति इति प्रयोगः न भवति। किमर्थं? परि इत्यस्य तत्र उपरि इत्यर्थः अस्ति। तर्हि भिन्न भिन्न केवलम् अर्थद्वये तसिल् प्रत्ययः भवति। एकत्र सर्व इत्यर्थे परिशब्दात्, अनन्तरम् अभि इत्यस्य पार्श्वद्वये इत्यर्थः। उभयम्। अग्रिमं सूत्रं सप्तम्यास्त्रल्। सप्तम्याः त्रल्। सप्तमी विभक्तेः सप्तम्याः किं सर्वनाम बहुभ्यः अद्व्यादिभ्यः इति सूत्रम्। किं सर्वनाम बहुभ्यः अद्व्यादिभ्यः इति सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं यथापूर्वं भवति। किमादिभ्यः किमादिभ्यः सप्तम्यन्तेभ्यः अद्व्यादिभ्यः त्रल् इत्यर्थः। कस्मिन् इत्यर्थे कुतः, कुत्र इति प्रयोगः भवति। कस्मिन् इत्यर्थे कुत्र, कः, तस्मादेव कुत्रतः इति न, कुत्रतः। तर्हि पश्यतु, किम् इति शब्दः स्पष्टः सूत्रार्थः। तत्र सूत्रार्थः स्पष्टः। किमादिभ्यः सप्तम्यन्तेभ्यः अद्व्यादिभ्यः त्रल्, त्रल् इत्यर्थः। सप्तम्यन्तेभ्यः अद्व्यादिभ्यः त्रल् इत्यर्थः। किं शब्दः, किं शब्दः ङी प्रत्ययः, किं ङी त्रल्। एकं तु अहं विस्तरेण वदामि। किं, किं शब्दः ङी प्रत्ययः, कारण सप्तम्यन्त शब्दः ङी प्रत्ययः, त्रल् प्रत्ययः। सुबोधातु प्रातिपदिकयोः इति ङी प्रत्ययस्य लोपः भवति। किं, किं त्र, किमः कु, किमः कु, कु आदेशः भवति।
तर्हि कु त्र त्रल् मध्ये लकारः इत्यस्ति स्वरनिमित्तमस्ति लिति च लिति स्वरनिमित्तमस्ति त्रल् तर्हि तत्र त्र कु इति अनन्तरं त्र कुतिहोः सॉरी कुतिहोः इति सूत्रं कुतिहोः इति सूत्रेण तत्र तकारादिप्रत्ययः परे अस्ति खलु कुतिहोः तकारादिप्रत्ययः परे अस्ति विभक्तिप्रत्ययः अस्तु तर्हि कु इति भवति कुतिहोः इति कुत्र इति सुप्रत्ययः भवति अव्ययसंज्ञा भवति सुप्रत्ययस्य लुक् लोपः भवति कुत्र इति रूपम् द्वितीयं रूपमस्ति अन्य सर्वं समानं किं किमस्ति भवन्तः कर्तुं शक्नुवन्ति अग्रिमं रूपं यत्र यत्र इति यस्मिन् इत्यर्थे यत्र यच्छब्दः यच्छब्दात् त्रल् त्यदादीनामः इति अत्वं पररूपं तर्हि यत्र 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 इति रूपं भवति तत्र तस्मिन् इत्यर्थे तत्र तस्मिन् इत्यत्रे तच्छब्दः तद् इति शब्दात् त्रल् त्यदादीनामः इति तत्रापि अकारादेशं अक्त्वं पररूपत्वं तर्हि ता प्लस् त्र तत्र बहुशब्दः बहुशब्दात् त्र तत्रापि बहुषु इत्यर्थे बहुशब्दात् सुप् प्रत्ययः त्रल् प्रत्ययः बहु सुप् त्रल् सुबोधातु प्रातिपदिकयोः इति सुप् प्रत्ययस्य लोपः भवति बहुत्र बहुत्र इति रूपं भवति बहुत्र इति रूपं भवति एवं सप्तम्यास्त्रल् कुत्र यत्र तत्र बहुत्र